चली। ओम नमो तग्निः समिधा जनानां धेनुमिवायति मुखा सम्मादिवाय प्रभयायामृत्यानाः स्त्रीणाकमच्च ॐ तिरसे स्वाहा। ॐ मृदानं दिवो रतिं प्रतिव्यापितमानरणितया जातमग्निं माताविकुङ्कं माध्यमतिथिं जनानां मासन्नपाकरं जनयन्त देव एका देवाः। ॐ शिखाय भसता। ॐ प्रमाणिते ब्रह्मणाचादयामि सोमत्वा राजामृतेन नुमत्वाम्मा गुरुर्वर्यो वरुणते कृणोतु जयन्तत्वानुदेवा वदन्तु ॐ कवचाय हुम्नां विश्वतो मुखो विश्वतो बाहुरुतभ्यामाभूमिजनयन्देव एकः। ॐ नेत्रत्रयाय भूपताम्। ओम मानसो केतनये मान आयुते मानो बहुमानो द्वे पुरे रिहा मानो वेदानुद्रवामिनो बधीरेह विमुक्ता तदविद्वा हवामहे अस्त्राय फट्ट। हाथ जोड़ करके भगवान विश्वनाथ का ध्यान कृपया करेंगे। सभी लाइक कर दें, शेयर कर दें। ध्याये नित्यं महीसं रजतगिरिनिभं चारुचन्द्रावतंसं रतनाकलभोज्ज्वलाङ्गं प्रसन्नं पदमासीनं समन्तातिस्तुतमरगणैर्व्याघ्रक्रेतुं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पंचवेत्रं त्रिनेत्रं। प्रिय गुरु शंकर भगवान की जय। भगवान की आहुति प्रारंभ करेंगे। हरि ओम गणानान्तवा गणपति गंगवामहे प्रियाणान्तवा प्रियपति गंगवामहे निधीनान्तवा निधिपति गंगवामहे वधूममयामजानि गर्भदमात्मजाति गर्भदम्ना गणपति स्वाहा। स्वाहा। सूचीभिः संयन्तु त्वा स्वाहा। स छन्दसया वृतः स प्रमारिकयः सकृदेभ्याः पूर्वेकान्तं तामनुधृतिरानबालेभिरेरतियो नरतमिन्द स्वाहा। जाग्रतो दूरमुदेकदेवं तत् सुकृतैवेते दूरङ्गमं ज्योतिकां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु स्वाहा। मण्डपदो मणिगणोजितनेन क्रीडवन्ति विदते कुटीराः जतपूर्वं दशमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु स्वाहा। ज्योतिरन्तरमृतं त्रिजासु यस्मान् नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु स्वाहा। जेनेदं भूतं भुवनं भविकं परिगृहीतममृतेन सर्वं मा जेन चिकित्सायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु स्वाहा। सामनिजुगुङ्कि तस्मिन् प्रतिष्ठिता रतना भाविवाराः दशमोचितगुं सर्वमूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु स्वाहा। सामनिजुगुङ्कि तस्मिन् प्रतिष्ठिता रतना भाविवाराः दशमोचितगुं सर्वमूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु स्वाहा। देवरवाणिवचनमनुज्ञानेन विष्णुविभाजिनैव प्रतिष्ठितं दिनं विषयं तन्मे मनः शिवसङ्कल्पमस्तु स्वाहा। सहस्रशीरिका पुरुषः सहस्राक्ष सहस्रपात सभूमिकुं सर्वतुर्वाततिषताङ्गुलं स्वाहा। सूर्येण सर्वं दद्भूतं ददभाव्यं माभूतां प्रथमशेषानोजदन्तेनातिरुहति स्वाहा। एतावान् महिमातो जायाश्च पूरुका पादु च विद्वाभूतानि त्रिपादस्यामृतं दिवे स्वाहा। पुरुषा पादोषेया भवत् पुनः ततो भगवन् विक्रामस्तातनानुसनेभे स्वाहा। विराजो सजातो अत्यर्थभूमिमतो पुरः स्वाहा। संप्रगदाज्यं नामदोत्ताचक्रे वाजव्यानारण्या ग्राम्या च ये स्वाहा। कृपया लाइक करें, चैनल को सब्सक्राइब करें। स्वाहा।